तस्य कार्यतया जीव वृत्तिर्भवति बाधिता उपप्रभा यथा सूर्यं प्रकाशयितुमक्षमा तद्वदेव चिदाभास चैतन्यं वृत्तिसंस्थितं स्वप्रकाशं परं ब्रह्म प्रकाशयितुमक्षमम् प्रचण्डातपमध्यस्थ दीपवन्नष्टदीधितिः तत्तेजसाभिभूतं सल्लीनोपाधितया ततः बिम्बभूतपरब्रह्म मात्रं भवति केवलं यथापनीते त्वादर्शे प्रतिबिम्बमुखं स्वयं मुखमात्रं भवेत्तद्वद् एतच्चोपाधिसंशयात् घटाज्ञाने यथा वृत्त्या व्याप्तया बाधिते सति घटं विस्फुरयत्येष चिदाभासः स्वतेजसा न तथा स्वप्रभे ब्रह्मण्याभास उपयुज्यते अतएव मतं वृत्ति व्याप्यत्वं वस्तुनः सतां न फलव्याप्यता तेन न विरोधः परस्परम् श्रुत्योदितस्ततो ब्रह्म ज्ञेयं बुद्ध्यैव सूक्ष्मया प्रज्ञामान्द्यं भवेद्येषां तेषां न श्रुतिमात्रतः स्यादखण्डाकारवृत्तिर्विना तु मननादिना श्रवणान्मननाध्यानात् तात्पर्येण निरन्तरम् बुद्धेः सूक्ष्मत्वमायादि ततो वस्तुपलभ्यते मन्दप्रज्ञावतां तस्मात् करणीयं पुनः पुनः श्रवणं मननं ध्यानं सम्यग्वस्तुपलब्धये सर्ववेदान्तवाक्यानां षड्भिर्लिङ्गैः सदद्वये परे ब्रह्मणि तात्पर्य निश्चयं श्रवणं विदुः श्रुतस्यैवाद्वितीयस्य वस्तुनः प्रत्यगात्मनः वेदान्तवाक्यानुगुण युक्तिभिस्त्वनुचिन्तनौ मननौ तच्छ्रुतार्थस्य साक्षात्करणकारणम् विजातीयशरीरादि प्रत्ययत्यागपूर्वकं सजातीयात्मवृत्तीनां प्रवाहकरणं यथा तैलधारावदच्छिन्न वृत्त्या तद्ध्यानमिष्यते तावत्कालं प्रयत्नेन कर्तव्यं श्रवणं सदा प्रमाणसंशयो यावत् स्वबुद्धेर्न निवर्तते प्रमेयसंशयो यावत् तावत्तु श्रुतियुक्तिभिः आत्मयाथार्थ्यनिश्चित्यै कर्तव्यं मननं मुहुः विपरीतात्मधीर्यावन्न विनश्यति चेतसि तावन्निरन्तरं ध्यानं कर्तव्यं मोक्षमिच्छता यावन्न तर्केण निरासितोऽपि दृश्यप्रपञ्चस्त्व परोक्षबोधात्
विलीयते तावदमुष्य भिक्षोर्ध्यानादि सम्यक् करणीयमेव सविकल्पो निर्विकल्प इति द्वेधा निगद्यते समाधि सविकल्पस्य लक्षणं वच्मि तच्छृणु ज्ञात्राद्यविलयेनैव ज्ञेये ब्रह्मणि केवले तदाकाराकारितया चित्तवृत्तेरवस्थितिः सद्भिः स एव विज्ञेयः समाधिः सविकल्पकः मृद एवाबभानेऽपि मृण्मयद्विपभानवत् सन्मात्रवस्तुभानेऽपि त्रिपुटे भाति सन्मये समाधिरत एवायं सविकल्प इतीर्यते ज्ञात्रादिभावमुत्सृज्य ज्ञेयमात्रा स्थितिर्दृढा मनसो निर्विकल्पः स्यात् समाधिर्योगसंगितः जले निक्षिप्तलवणं जलमात्रतया स्थितं पृथङ् न भाति किन्वम्भ एकमेवावभासते यथा तथैव सा वृत्तिर्ब्रह्ममात्रतया स्थिता पृथङ् न भाति ब्रह्मैवाद्वितीयमवभासते ज्ञात्रादिकल्पनाभावान् मतोऽयं निर्विकल्पकः वृत्तेः सद्भावबाधाभ्यामुभयोर्भेद इष्यते समाधिसुप्तयोर्ज्ञानं चाज्ञानं सुप्त्यात्र नेष्यते सविकल्पो निर्विकल्पः समाधिर्द्वाभिमौ हृदि मुमुक्षोर्यत्नतः कार्यौ विपरीतनिवृत्तये कृतोऽस्मिन् विपरीताय भावनाया निवर्तनम् ज्ञानस्याप्रतिबद्धत्वं सदानन्दश्च सिद्ध्यते दृश्यानुविद्धः शब्दानुविद्धश्चेति द्विधा मतः सविकल्पस्तयोर्यत्तल्लक्षणं वच्मि तच्छृणु कामादिप्रत्ययैर्दृश्यैः संसर्गो यत्र दृश्यते सोऽयं दृश्यानुविद्धः स्यात् समाधिः सविकल्पकः अहं ममेदमित्यादि कामक्रोधादिवृत्तयः दृश्यन्ते येन सन्दृष्टा दृश्यन्ते येन सन्दृष्टा दृश्याः स्युरहमादयः कामादिसर्ववृत्तीनां दृष्टारमविकारिणम् साक्षिणं स्वं विजानीयाद्यस्ताः पश्यति निष्क्रियः कामादीनामहं साक्षी दृश्यन्ते ते मया ततः इति साक्षितयात्मानं जानत्यात्मनि साक्षिणं दृश्यं कामादिसकलं स्वात्मन्येव विलापयेत् नाहं देहो नाप्यसुर्नाक्षवर्गो नाहङ्कारो नो मनो नापि बुद्धिः अन्तस्तेषां चापि तद्विक्रियाणां
साक्षी नित्यः प्रत्यगेवाहमस्मि। वाचः साक्षी प्राणवृत्तेश्च साक्षी बुद्धेः साक्षी बुद्धिवृत्तेश्च साक्षी चक्षुश्रोत्रादीन्द्रियाणां च साक्षी साक्षी नित्यः प्रत्यगेवाहमस्मि। नाहं स्थूलो नापि सूक्ष्मो न दीर्घो नाहं बालो नो युवा नापि वृद्धः नाहं काणो नापि मूको न षण्डः साक्षी नित्यः प्रत्यगेवाहमस्मि। नास्म्यागन्ता नापि गन्ता न हन्ता नाहं कर्ता न प्रयोक्ता न वक्ता नाहं भोक्ता नो सुखी नैव दुःखी साक्षी नित्यः प्रत्यगेवाहमस्मि। नाहं योगी नो वियोगी न रागी नाहं क्रोधी नैव कामी न लोभी नाहं बद्धो नापि युक्तो न मुक्तः साक्षी नित्यः प्रत्यगेवाहमस्मि। नान्तःप्रज्ञो नो बहिःप्रज्ञको वा नैव प्रज्ञो नापि चाप्रज्ञ एषः नाहं श्रोता नापि मन्ता न बोद्धा साक्षी नित्यः प्रत्यगेवाहमस्मि। न मेऽस्ति देहेन्द्रियबुद्धियोगो न पुण्यलेशोऽपि न पापलेशः क्षुधा पिपासादिषडूर्मिदूरः सदा विमुक्तोऽस्मि चिदेव केवलः। अपाणिपादोऽहमवागचक्षुषी अप्राण एवास्म्यमनाह्य बुद्धिः व्योमेव पूर्णोऽस्मि विनिर्मलोऽस्मि सदैकरूपोऽस्मि चिदेव केवलः। इति स्वमात्मानमवेक्षमाणः प्रतीतदृश्यं प्रविलापयन् सदा जहाति विद्वान् विपरीतभावम् स्वाभाविकं भ्रान्तिवशात् प्रतीतम् विपरीतात्मता स्फूर्ति रेव मुक्तिरितीर्यते सदा समाहितस्यैव सैषा सिद्ध्यति नान्यथा। न वेशभाषाभिरमुष्य मुक्तिर्या केवलाखण्डचिदात्मना स्थितिः तत्सिद्धये स्वात्मनि सर्वदा स्थितो जह्यादहं तां ममतामुपाधौ। स्वात्मतत्त्वं समालम्ब्य कुर्यात् प्रकृतिनाशनं तेनैव मुक्तो भवति नान्यथा कर्मकोटिभिः। ज्ञात्वा देवं सर्वपाशापहानिः क्षीणैक्लेशैर्जन्ममृत्युप्रहानिः इत्येवैषा वैदिकी वाग्ब्रवीति क्लेशक्षत्यां जन्ममृत्युप्रहानिम्। भूयो जन्माद्यप्रसक्तिर्विमुक्तिः क्लेशक्षत्यां भाति जन्माद्यभावः। क्लेशक्षत्या हेतुरात्मैकनिष्ठा तस्मात् कार्याह्यात्मनिष्ठा मुमुक्षोः। क्लेशाः स्युर्वासना एव
जन्तोर्जन्मादिकारणम् ज्ञाननिष्ठाग्निना दाहे तासां नो जन्म हेतुता। बीजान्यग्निप्रदग्धानि न रोहन्ति यथा पुनः ज्ञानदग्धैस्तथा क्लेशैर्नात्मा सम्पद्यते पुनः। तस्मान्मुमुक्षोः कर्तव्या ज्ञाननिष्ठा प्रयत्नतः निःशेषवासनाक्षत्यै विपरीतनिवृत्तये। ज्ञाननिष्ठा तत्परस्य नैव कर्मोपयुज्यते कर्मणो ज्ञाननिष्ठाया न सिद्ध्यति सह स्थितिः। परस्परविरुद्धत्वात् तयोर्भिन्नस्वभावयोः कर्तृत्वभावना पूर्वं कर्मज्ञानं विलक्षणम्। देहात्मबुद्धैर्विच्छित्यै ज्ञानं कर्म विवृद्धये अज्ञानमूलकं कर्म ज्ञानं तु भयनाशकम्। ज्ञानेन कर्मणो योगः कथं सिद्ध्यति वैरिणा सह योगो न घटते यथा तिमिरतेजसोः। निमेषोन्मेषयोर्वापि तथैव ज्ञानकर्मणोः प्रतीचीं पश्यतः पुंसां कुतः प्राचीविलोकनम्। प्रत्यक्प्रवणचित्तस्य कुतः कर्मणि योग्यता। ज्ञानैकनिष्ठा निरतस्य भिक्षोर्नैवावकाशोऽस्ति हि कर्मतन्त्रे। तदेव कर्मास्य तदेव सन्ध्या तदेव सर्वं न ततोऽन्यदस्ति। बुद्धिकल्पितमालिन्य क्षालनं स्नानमात्मनः तेनैव शुद्धिरेतस्य न मृदा न जलेन च। स्वस्वरूपे मनस्थानमनुष्ठानं तदिश्यते करणत्रयसाध्यं यत्तन्मृषा तदसत्यतः। विनिषिध्याखिलं दृश्यं स्वस्वरूपेण या स्थितिः सा सन्ध्या तदनुष्ठानं तद्दानं तद्धि भोजनम्। विज्ञातपरमार्थानां शुद्धसत्त्वात्मनां सतां यतीनां किमनुष्ठानं स्वानुसन्धिं विना परम्। तस्मात् क्रियान्तरं त्यक्त्वा ज्ञाननिष्ठा परो यतिः सदात्मनिष्ठया तिष्ठेन्निश्चलस्तत्परायणः। कर्तव्यं स्वोचितं कर्म योगमारोढुमिच्छता आरोहणं कुर्वतस्तु कर्मणारोहणं मतम्। योगं समारोहति यो मुमुक्षुः क्रियान्तरं तस्य न युक्तमीषत्। क्रियान्तरासक्तमनाः पतत्यसौ तालद्रुमारोहणकर्तृवद्ध्रुवम्। योगारूढस्य सिद्धस्य कृतकृत्यस्य धीमतः नास्त्येव हि बहिर्दृष्टिः का कथा तत्र कर्मणाम्। दृश्यानुविद्धा कथितः
समाधिः सविकल्पकः। शुद्धोऽहं बुद्धोऽहं प्रत्यग्रूपेण नित्यसिद्धोऽहं शान्तोऽहमनन्तोऽहं सततपरानन्दसिन्धुरेवाहम्। आद्योऽहमनाद्योऽहं वाङ्मनसा साध्यवस्तुमात्रोऽहं निगमवचो वेद्योऽह मनवद्याखण्डबोधरूपोऽहम्। विदिताविदितान्योऽहं माया तत्कार्यलेशशून्योऽहं केवलदृगात्मकोऽहं संविन्मात्रः सकृद्विभातोऽहम्। अपरोऽहमनपरोऽहं बहिरन्तश्चापि पूर्ण एवाहम् अजरोऽहमक्षरोऽहं नित्यानन्दोऽहमद्वितीयोऽहम्। प्रत्यगभिन्नमखण्डं सत्यज्ञानादिलक्षणं शुद्धं श्रुत्यवगम्यं तथ्यं ब्रह्मैवाहं परं ज्योतिः। एवं सन्मात्रगाहिन्या वृत्त्या तन्मात्रगाहकैः शब्दैः समर्पितं वस्तु भावयेन्निश्चलो यतिः। कामादिदृश्य प्रविलापपूर्वकं शुद्धोऽहमित्यादिकशब्दमिश्रः दृश्येव निष्ठस्य य एष भावः शब्दानुविद्धः कथितः समाधिः। दृश्यस्यापि च साक्षित्वात् समुल्लेखनमात्मनि निवर्तकमनोवस्था निर्विकल्प इतीर्यते। सविकल्पसमाधिं यो दीर्घकालं निरन्तरं संस्कारपूर्वकं कुर्यान्निर्विकल्पोऽस्य सिद्ध्यति। निर्विकल्पकसमाधिनिष्ठया तिष्ठतो भवति नित्यता ध्रुवम् उद्भवाद्यपगतिर्निरर्गला नित्यनिश्चलनिवन्तनिर्वृतिः। विद्वानहमिदमिति वा किञ्चिद् बाह्याभ्यन्तरवेदनशून्यः स्वानन्दामृतसिन्धुनिमग्न स्तूष्णीमास्ते कश्चिदनन्यः। निर्विकल्पं परं ब्रह्म यत्तस्मिन्नेव निष्ठिताः एते धन्या एव मुक्ता जीवन्तोऽपि बहिर्दृशाम्। यथा समाधित्रिदयं यत्नेन क्रियते हृदि तथैव बाह्यदेशेऽपि कार्यं द्वैतो निवृत्तये। तत्प्रकारं प्रवक्ष्यामि निशामय समासतः अधिष्ठानं परं ब्रह्म सच्चिदानन्दलक्षणम्। तत्राध्यस्तमिदं भाति नामरूपात्मकं जगत् सत्त्वं चित्त्वं तथानन्दरूपं यद्ब्रह्मणस्त्रयम्। अध्यस्तजगतो रूपं नामरूपमिदं द्वयम् एतानि सच्चिदानन्द नामरूपाणि पञ्च च। एकीकृत्योच्यते मूर्खैरिदं विश्वमिति भ्रमात् शैत्यं श्वेतं रसं द्राव्यं तरंग इति नाम च। एकीकृत्य तरंगोऽयमिति निर्दिश्यते यथा
आरोपिते नामरूपे उपेक्ष्य ब्रह्मणः सतः स्वरूपमात्रग्रहणं समाधिर्बाह्य आदिमः सच्चिदानन्दरूपस्य सकाशात् ब्रह्मणो यति नामरूपे पृथक् कृत्वा ब्रह्मण्येव विलापयन् अधिष्ठानं परं ब्रह्म सच्चिदानन्दमद्वयम् यत्तदेवाहमित्येव निश्चितात्मा भवेद्ध्रुवम् इयं भूर्न सन्नापि तोयं न तेजो न वायुर्नखं नापि तत्कार्यजातम् यदेषामधिष्ठानभूतं विशुद्धं सदेकं परं सत्तदेवाहमस्मि न शब्दो न रूपं न च स्पर्शको वा तथा नो रसो नापि गन्धो न चान्यः यदेषामधिष्ठानभूतं विशुद्धं सदेकं परं सत्तदेवाहमस्मि न सद्द्रव्यजातं गुणा न क्रिया वा न जातिर्विशेषो न चान्यः कदापि यदेषामधिष्ठानभूतं विशुद्धं सदेकं परं सत्तदेवाहमस्मि न देहो न चाक्षाणि न प्राणवायुर्मनो नापि बुद्धिर्न चित्तं ह्यहं धीः यदेषामधिष्ठानभूतं विशुद्धं सदेकं परं सत्तदेवाहमस्मि न देशो न कालो न दिग्वापि सत्स्यान्न वस्त्वन्तरं स्थूलसूक्ष्मादिरूपं यदेषामधिष्ठानभूतं विशुद्धं सदेकं परं सत्तदेवाहमस्मि एतदृश्यं नामरूपात्मकं यो धिष्ठानं तद्ब्रह्म सत्यं सदेति गच्छंस्तिष्ठन् वा शयानोऽपि नित्यं कुर्याद्विद्वान् बाह्यदृश्यानुविद्धम् अध्यस्तनामरूपादि प्रविलापेन निर्मलम् अद्वैतं परमानन्दं ब्रह्मैवास्मीति भावयेत् निर्विकारं निराकारं निरञ्जनमनामयम् आद्यन्तरहितं पूर्णं ब्रह्मैवाहं न संशयः निष्कलङ्कं निरातङ्कं त्रिविधच्छेदवर्जितम् आनन्दमक्षरं मुक्तं ब्रह्मैवास्मीति भावयेत् निर्विशेषं निराभासं नित्यमुक्तमविक्रियं प्रज्ञानैकरसं सत्यं ब्रह्मैवास्मीति भावयेत् शुद्धं बुद्धं तत्त्वसिद्धं परं प्रत्यगखण्डतं स्वप्रकाशं पराकाशं ब्रह्मैवास्मीति भावयेत् सुसूक्ष्ममस्तितामात्रं निर्विकल्पं महत्तमं केवलं परमाद्वैतं ब्रह्मैवास्मीति भावयेत् इत्येवं निर्विकारादि शब्दमात्रसमर्पितं ध्यायतः केवलं वस्तु लक्ष्ये चित्तं प्रतिष्ठति ब्रह्मानन्दरसावेशा देकीभूय तदात्मना वृत्तेर्या निश्चलावस्था
स समाधिरकल्पकः उत्थाने वाप्यनुत्थाने प्यप्रमत्तो जितेन्द्रियः समाधिषट्कं कुर्वीत सर्वदा प्रयतो यतिः। विपरीतार्थधीर्यावन्न निःशेषं निवर्तते स्वरूपस्फुरणं यावन्न प्रसिद्ध्यत्य निर्गलम् तावत् समाधिषट्केन नयेत्कालं निरन्तरम् न प्रमादोऽत्र कर्तव्यो विदुषा मोक्षमिच्छता प्रमादे जृम्भते माया सूर्यापाये तमो यथा स्वानुभूतिं परित्यज्य न तिष्ठन्ति क्षणं बुधाः स्वानुभूतौ प्रमादो यः स मृत्युर्न यमः सताम् अस्मिन् समाधौ कुरुते प्रयासं यस्तस्य नैवास्ति पुनर्विकल्पः सर्वात्मभावोऽप्यमुनैव सिद्ध्येत् सर्वात्मभावः खलु केवलत्वम् सर्वात्मभावो विदुषो ब्रह्मविद्याफलं विदुः जीवन्मुक्तस्य तस्यैव स्वानन्दानुभवः फलम् योऽहं ममेत्याद्य सदात्मगाहको ग्रन्थिर्लयं याति स वासनामयः समाधिना नश्यति कर्मबन्धो ब्रह्मात्मबोधो प्रतिबन्धयिष्यते एष निष्कण्टकः पन्था मुक्तेर्ब्रह्मात्मना स्थितेः शुद्धात्मनां मुमुक्षूणां यत्सदेकत्वदर्शनम् तस्मात् त्वं चाप्यप्रमत्तः समाधीन् कृत्वा ग्रन्थिं साधु निर्दैह्ययुक्तः नित्यं ब्रह्मानन्दपीयूषसिन्धौ मज्जन् क्रीडन् मोदमानो रमस्व निर्विकल्पसमाधिर्यो वृत्तिर्नैश्चल्यलक्षणा तमेव योग इत्याहुर्योगशास्त्रार्थको विदाः अष्टाभङ्गानि योगस्य यमो नियम आसनं प्राणायामस्तथा प्रत्याहारश्चापि च धारणा ध्यानं समाधिरित्येव निगदन्ति मनीषिणः सर्वं ब्रह्मेति विज्ञानादिन्द्रियग्रामसंयमः यमोऽयमिति सम्प्रोक्तोऽभ्यसनीयो मुहुर्मुहुः सजातीयप्रवाहश्च विजातीयतिरस्कृतिः नियमो हि परानन्दो नियमात् क्रियते बुधैः सुखेनैव भवेद्यस्मिन्नजस्रं ब्रह्मचिन्तनम् आसनं तद्विजानीयादितरत्सुखनाशनं चित्तादिसर्वभावेषु ब्रह्मत्वेनैव भावनात् निरोधः सर्ववृत्तीनां प्राणायामः स उच्यते निषेधनं प्रपञ्चस्य रेचकाख्यः समीरणः ब्रह्मैवास्मीति या वृत्तिः
पूरको वायुरीरितः ततस्तद्वृत्तिनैश्चल्यम् कुम्भकः प्राणसंयमः अयं चापि प्रबुद्धानामज्ञानां प्राणपीडनं विषयेष्वात्मतां त्यक्त्वा मनसश्चितिमज्जनम् प्रत्याहारः स विज्ञेयोऽभ्यसनीयो मुमुक्षुभिः यत्र यत्र मनो याति ब्रह्मणस्तत्र दर्शनात् मनसो धारणं चैव धारणा सा परामता ब्रह्मैवास्मीति सद्वृत्या निरालम्बतया स्थितिः ध्यानशब्देन विख्याता परमानन्ददायिनी निर्विकारतया वृत्त्या ब्रह्माकारतया पुनः वृत्तिविस्मरणं सम्यक् समाधिर्ध्यानसंज्ञिकः समाधौ क्रियमाणे तु विघ्नाह्यान्ति वैबलात् अनुसन्धानराहित्य मालस्यं भोगलालसं भयं तमश्च विक्षेप स्तेजस्पन्दश्च शून्यता एवं यद्विघ्नबाहुल्यं त्याज्यं तद्ब्रह्मविज्जनैः विघ्नानेतान् परित्यक्त्वा प्रमादरहितो वशी समाधिनिष्ठया ब्रह्म साक्षाद्भवितुमर्हसि इति गुरुवचनाच्छ्रुतिप्रमाणात् परमवगम्य स्वतत्वमात्मयुक्त्या प्रशमितकर्णः समाहितात्मा क्वचिदचलाकृतिरात्मनिष्ठितोऽभूत् बहुकालं समाधाय स्वस्वरूपे तु मानसम् उत्थाय परमानन्दात् गुरुमेत्य पुनर्मुदा प्रणामपूर्वकं धीमान् सगद्गदमुवाचः नमो नमस्ते गुरवे नित्यानन्दस्वरूपिणे मुक्तसंगाय शान्ताय त्यक्ताहन्ताय ते नमः दयाधाम्ने नमो भूम्ने महिम्नः पारमस्यते नैवास्ति यत्कटाक्षेण ब्रह्मैवाभवमद्वयम् किं करोमि क्व गच्छामि किं गृह्णामि त्यजामि किं यन्मया पूरितं विश्वं महाकल्पाम्बुना यथा मयि सुखबोधपयोधौ महति ब्रह्माण्डबुद्बुदसहस्रम् मायामयेन मरुता भूत्वा भूत्वा पुनस्तिरोधत्ते नित्यानन्दस्वरूपोऽह मात्माहं त्वदनुग्रहात् पूर्णोऽहमनवद्योऽहं केवलोऽहं च सद्गुरो अकर्ताहमवोक्ताहमविकारोऽहमक्रियः आनन्दघन एवाह मसङ्गोऽहं सदाशिवः त्वत्कटाक्षवरचान्द्रचन्द्रिका पातधूतभवतापजश्रमः प्राप्तवानहमखण्डवैभवा नन्दमात्मपदमक्षयं क्षणात् छायया स्पृष्टमुष्णं वा शीतं वा दुष्टुषुष्ठु वा न स्पृशत्येव यत्किञ्चित् तत्त्वमसि त्वमेव विद्धि माम्।
पुरुषं तद्विलक्षणम् न साक्षिणं साक्ष्यधर्मा न स्पृशन्ति विलक्षणम् अविकारमुदासीनं गृहधर्माः प्रदीपवत् रवेर्यथा कर्मणि साक्षिभावो बह्नेर्यथा बायसि दाहकत्वम् रज्जोर्यथारोपितवस्तुसङ्गस्तथैव कूटस्थचिदात्मनो मे इत्युक्त्वा स गुरुं स्तुत्वा प्रश्रयेण कृतानतिः मुमुक्षोरुपकाराय पृष्टव्यांशमपृच्छत जीवन्मुक्तस्य भगवन्ननुभूतेश्च लक्षणम् विदेहमुक्तस्य च मे कृपया ब्रूहि तत्त्वतः श्रीगुरुः वक्ष्ये तुभ्यं ज्ञानभूमिकाया लक्षणमादितः ज्ञाते यस्मिंस्त्वया सर्वं ज्ञातं स्यात् पृष्ठमद्य यत् ज्ञानभूमिः शुभेच्छा स्यात् प्रथमा समुदीरिता विचारणा द्वितीया तु तृतीया तनुमानसी सत्त्वापत्तिश्चतुर्थी स्यात् ततो संसक्तिनामिका पदार्थाभावेना षष्ठी सप्तमी तुर्यगा स्मृता स्थितः किं मूढ एवासि प्रेक्ष्योऽहं शास्त्रसज्जनैः वैराग्यपूर्वमिच्छेदि शुभेच्छा चोच्यते बुधैः शास्त्रसज्जनसम्पर्क वैराग्याभ्यासपूर्वकं सदाचारप्रवृत्तिर्या प्रोच्यते सा विचारणा विचारणा शुभेच्छाभ्यामिन्द्रियार्थेष्वरक्तता यत्र सा तनुतामेति प्रोच्यते तनुमानसी भूमिका तृतीयाभ्यासाच्चित्तेऽर्थ विरतेर्वशात् सत्त्वात्मनि स्थिते शुद्धे सत्त्वापत्ति रुदाहृता दशाचतुष्टयाभ्यासा दसंसर्गफला तु या रूढसत्त्वचमत्कारा प्रोक्ता संसक्तिनामिका भूमिका पञ्चकाभ्यासात् स्वात्मारामतया भृशम् आभ्यन्तराणां बाह्यानां पदार्थानामभावनात् परप्रयुक्तेन चिर प्रयत्नेनावबोधनं पदार्थाभावना नाम षष्ठी भवति भूमिका षड्भूमिका चिराभ्यासात् भेदस्यानुपलम्भनात् यत्स्वभावैकनिष्ठत्वं सा ज्ञेया तुर्यगा गतिः इदं ममेति सर्वेषु दृश्यभावेष्वभावना जागृज्जागृदिति प्राहुर्महान्तो ब्रह्मवित्तमाः विदित्वा सच्चिदानन्दे मयि दृश्यपरम्परां नामरूपपरित्यागो जाग्रत् स्वप्नः समीर्यते
परिपूर्णचिदाकाशे मयि बोधात्मतां विना न किञ्चिदन्यदस्तीति जाग्रत्सुप्तिः समीर्यते। मूलाज्ञानविनाशेन कारणाभासचेष्टितैः बन्धो न मेऽस्ति स्वल्पोऽपि स्वप्नजाग्रदितीर्यते। कारणाज्ञाननाशाद्य दर्शनदृश्यता न कार्यमस्ति तज्ज्ञानं स्वप्नः समीर्यते। अतिसूक्ष्मविवर्षेण स्वधिवृत्तिरचञ्चला विलीयते यदा बोधे स्वप्नषुप्तिरितीर्यते। चिन्मयाकारमतयो धीवृत्तिप्रसरैर्गतः आनन्दानुभवो विद्वन् सुप्तिजाग्रदितीर्यते। वृत्तौ चिरानुभूतान्तरानन्दानुभवस्थितौ समात्मतां यो यात्येष सुप्तिस्वप्न इतीर्यते। दृश्यधीवृत्तिरेतस्य केवली भावभावना परं बोधैकतावाप्तिः सुप्तिरितीर्यते। परब्रह्मपदाभादि निर्विकारैकरूपिणी सर्वावस्थासुधारैका तुर्याख्या परिकीर्तिता। इत्यवस्थासमुल्लासं विमृशन्मुच्यते सुखी शुभेच्छादित्रयं भूमि भेदाभेदयुतं स्मृतम्। यथावद्भेदबुद्ध्येदं जगज्जाग्रदितीर्यते अद्वैते स्थैर्यमायाते द्वैते च प्रशमं गते। पश्यन्ति स्वप्नवल्लोकं तुर्यभूमिषु योगतः पञ्चमीं भूमिमारुह्य सुषुप्तिपदनामिकाम्। शान्ताशेषविशेषांशस्तिष्ठेदद्वैतमात्रके अन्तर्मुखतया नित्यं षष्ठीं भूमिमुपाश्रितः। परिश्रान्ततया गाढ निद्रालुरिव लक्ष्यते कुर्वन्नभ्यासमेतस्यां भूम्यां सम्यग् विवासनः। तुर्यावस्थां सप्तभूमिं क्रमात् प्राप्नोति योगिराट् विदेहमुक्तिरेवात्र तुर्यातीतदशोच्यते। यत्र नासन्न सच्चापि नाहं नाप्यनहं कृतिः केवलं क्षीणमनन आस्ते द्वैतेति निर्भयः। अन्तःशून्यो बहिःशून्यः शून्यकुम्भ इवाम्बरे अन्तः पूर्णो बहिः पूर्णः पूर्णकुम्भ इवार्णवे। यथा स्थितमिदं सर्वं व्यवहारवतोऽपि च अस्तं गतं स्थितं व्योम स जीवन्मुक्त उच्यते। नोदेति नास्तमायाति सुखदुःखे मनः प्रभा यथा प्राप्तस्थितिर्यस्य स जीवन्मुक्त उच्यते। यो जागर्ति सुषुप्तिस्थो यस्य जाग्रन्न विद्यते यस्य निर्वासनो बोधः स जीवन्मुक्त उच्यते।
रागद्वेषभयादीना मनुरूपं चरन्नपि योऽन्तर्व्योम वदत्यच्छः स जीवन्मुक्त इष्यते। यस्य नाहङ्कृतो भावो बुद्धिर्यस्य न लिप्यते कुर्वतो वापि स जीवन्मुक्त उच्यते। यः समस्तार्थजालेषु व्यवहार्यपि शीतलः परार्थेष्विव पूर्णात्मा स जीवन्मुक्त उच्यते। द्वैतवर्जितचिन्मात्रे पदे परमपावने अक्षुब्धचित्तविश्रान्तः स जीवन्मुक्त उच्यते। इदं जगदयं सोऽयं दृश्यजातमवास्तवम् यस्य चित्तेन स्फुरति स जीवन्मुक्त उच्यते। चिदात्माहं परात्माहं निर्गुणोऽहं परात्परः आत्ममात्रेण यस्तिष्ठेत् स जीवन्मुक्त उच्यते। देहत्रयातिरिक्तोऽहं शुद्धचैतन्यमस्म्यहं ब्रह्माहमिति यस्यान्त स जीवन्मुक्त उच्यते। यस्य देहादिकं नास्ति यस्य ब्रह्मेति निश्चयः परमानन्दपूर्णो यः स जीवन्मुक्त उच्यते। अहं ब्रह्मास्म्यहं ब्रह्मेति निश्चयः चिदहं चेति स जीवन्मुक्त उच्यते। जीवन्मुक्तिपदं त्यक्त्वा स्वदेहे कालसात्कृते विशत्यदेहमुक्तित्वं पवनो स्पन्दतामिव। ततस्तत्सम्बभूवासौ यद्गिरामप्यगोचरं यच्छून्यवादिनां शून्यं ब्रह्म ब्रह्मविदां च यत्। विज्ञानं विज्ञानविदां मलानां च मलात्मकं पुरुषः सांख्यदृष्टीनाम् ईश्वरो योगवादिनाम्। शिवः शैवागमस्थानां कालः कालैकवादिनां यत्सर्वशास्त्रसिद्धान्तं यत्सर्वहृदयानुगं यत्सर्वं सर्वगं वस्तु तत्तत्त्वं तदसौ स्थितः ब्रह्मैवाहं चिदेवाहमेवं वापि न चिन्त्यते। चिन्मात्रेव यस्तिष्ठेत् विदेहो मुक्त एव सः। यस्य प्रपञ्चभानं न ब्रह्माकारमपीह न अतीतातीतभावो यो विदेहो मुक्त एव सः। चित्तवृत्तेरतीतो यश्चित्तवृत्त्यावभासकः चित्तवृत्तिविहीनो यो विदेहो मुक्त एव सः। जीवात्मेति परात्मेति सर्वचिन्ता विवर्जितः सर्वसंकल्पहीनात्मा विदेहो मुक्त एव सः। ओंकारवाच्यहीनात्मा सर्ववाच्यविवर्जितः अवस्थात्रयहीनात्मा विदेहो मुक्त एव सः।
अहि निर्वयनी सर्प निर्मोको जीववर्जितः वल्मीके पतितस्तिष्ठेत् तं सर्पो नाभिमन्यते। एवं स्थूलं च सूक्ष्मं च शरीरं नाभिमन्यते प्रत्यज्ञानशिखिध्वस्ते मिथ्याज्ञाने सहेतुके। नेति नेतीत्यरूपत्वा दशरीरो भवत्ययम् विश्वश्च तैजसश्चैव प्राज्ञश्चेति च ते त्रयम्। विराडिरण्यगर्भश्च ईश्वरश्चेति ते त्रयम्। ब्रह्माण्डं चैव पिण्डाण्डं लोकाभूरादयः क्रमात्। स्वस्वोपाधिलया देवो लीयन्ते प्रत्यगात्मनि तूष्णीमेव ततस्तूष्णीं तूष्णीं सत्यं न किञ्चन। कालभेदं वस्तुभेदं देशभेदं स्वभेदकं किञ्चिद्भेदं न तस्यास्ति किञ्चिद्वापि न विद्यते। जीवेश्वरेति वाक्ये च वेदशास्त्रेष्वहं त्विति इदं चैतन्यमेवेत्य अहं चैतन्यमित्यपि। इति निश्चयशून्यो यो विदेहो मुक्त एव सः ब्रह्मैव विद्यते साक्षात् वस्तुतो वस्तुतोऽपि च। तद्विद्याविषयं ब्रह्म सत्यज्ञानसुखात्मकं शान्तं च तदतीतं च परं ब्रह्म तदुच्यते। सिद्धान्तोऽध्यात्मशास्त्राणां सर्वापन्नव एव हि नाविद्यास्तीह नो माया शान्तं ब्रह्मैव तद्विना। प्रियेषु स्वेषु सुकृतमप्रियेषु च दुष्कृतं विसृज्य ध्यानयोगेन ब्रह्माप्येति सनातनम्। यावद्यावच्च सद्बुद्धे स्वयं सन्त्यज्यतेऽखिलम् तावत् परानन्दः परमात्मैव शिष्यते। यत्र यत्र मृतो ज्ञानी परमाक्षरवित् सदा परे ब्रह्मणि लीयेत न तस्योत्क्रान्तिरिष्यते। यद्यत् स्वाभिमतं वस्तु तत्यजन् मोक्षमश्नुते असङ्कल्पेन शस्त्रेण छिन्नं चित्तमिदं यदा। सर्वं सर्वगतं शान्तं ब्रह्म सम्पद्यते तदा। इति श्रुत्वा गुरोर्वाक्यं शिष्यस्तु छिन्न संशयः। ज्ञातगेयः सम्प्रणम्य सद्गुरोश्चरणाम्बुजं सतेन समनुज्ञातो ययौ निर्मुक्तबन्धनः। गुरुरेश सदानन्द सिन्धौ निर्मग्नमानसः पावयन् वसुधां सर्वां विचचार निरुत्तरः। इत्याचार्यस्य शिष्यस्य संवादेनात्मलक्षणं निरूपितं मुमुक्षूणां सुखबोधोपपत्तये। सर्ववेदान्त सिद्धान्त सारसंग्रहनामकः ग्रन्थोऽयं हृदयग्रन्थि विच्छित्यैरचितः सताम्। इति श्रीमत्परमहंसपरिव्राजकाचार्यस्य श्रीगोविन्दभगवत्पूज्यपादशिष्यस्य श्रीमच्छङ्करभगवतः कृतौ सर्ववेदान्तसिद्धान्तसारसंग्रह सम्पूर्णः। शुभं भवतु तमाम्। हरिः ओम् तत्सत्।